అందరికీ నమస్కారం. భక్తి సంగీతానికి స్వాగతం. నా పేరు శారదా కామేశ్వరి. ఓం మహాగణాధిపతయే నమః. ఓం శ్రీమాత్రే నమః. ఓం శివాయ గురవే నమః. శ్రీ మీనాక్షి స్తోత్రం. శ్రీవిద్యే శివవామభాగనిలయే శ్రీరాజరాజార్చితే శ్రీనాథాదిగురుస్వరూపవిభवे चिन्तामणिपीठिके श्रीवाणी गिरिजानुताङ्घ्रिकमले श्रीशाम्भवी श्रीशिवे मध्याह्ने मुदयध्वजादिवसुते मां पाहि मीनाम्बिके चक्रस्थे चतुरे चराचर जगन्नाथे जगत्पूजिते वार्ताळी वरदेवता भयकरे वक्षोजभारान्विते विद्ये वेदकलापमौलिगुलिके विद्युल्लता विग्रहे मध्ये पूर्णसुधारसार्द्रहृदये मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके कोटिराङ्गदरत्नकुण्डलधरे कोदण्डबाणाञ्चिते कोकाकारकुचद्वयो परिलसत् प्रालम्बिहाराञ्चिते सिञ्जन्नूपुरपादसारसमणि श्रीपादुकालङ्कृते मद्दारिद्र्यभुजङ्गगारुडखगे मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके ब्रह्मेशाच्युतगीयमानचरिते प्रेतासनान्तस्थिते पाशोदाङ्कुशचापबाणकलिते बालेन्दुचूडार्चिते बाले बालकुरङ्गलोलनयने बालार्ककोट्युज्ज्वले मुद्राराधितदैवते मुनिनुते मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके गन्धर्वामरयक्षपन्नगनुते गङ्गाधरालिङ्गिते गायत्री गरुडासने कमलजे सुश्यामले सुस्थिते खातीते खलदारुपावकशिखे खद्योतकोट्युज्ज्वले मन्त्राराधितदैवते मुनिनुते मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके नादे नारदमन्तुराद्यविनुते नादान्तनादात्मिके नित्ये नीलवतात्मिके निरुपमे नीवारसुकोपमे कान्ते कामकळे कदम्बनिलये कामे करान्तस्थिते मद्विद्ये मदभीष्टकल्पलतिके मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके वीणानादनिमीलितार्धनयने विस्रस्तचूळीभरे ताम्बूलारुणपल्लवाधरयुते ताटङ्कहारान्विते श्यामे चन्द्रकलावतम्नकलिते कस्तूरिकाफालिके पूर्णे कैरवबन्धुरूपवदने मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके शब्दब्रह्ममयी चराचरमयी ज्योतिर्मयी वाङ्मयी नित्यानन्दमयी निरञ्जनमयी तत्त्वमयी चिन्मयी तत्त्वातीतमयी परात्परमयी मायामयी श्रीमयी सर्वैश्वर्यमयी सदाशिवमयी मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके मां पाहि मीनाम्बिके इति श्रीमच्छङ्कराचार्यविरचितं श्रीमीनाक्षी स्तोत्रं सम्पूर्णं शुभम्।